अथ 32 सर्गः। सा सीता तच्छिरो दृष्ट्वा तच्चकार्मुकमुत्तमम् सुग्रीवप्रतिसंसर्गमाख्यातम् च हनूमता नयने मुखवर्णम् च भर्तुस्तत्सदृशम् मुखम् केशान् तदेशम् च तम् च चूडामणिम् शुभम् एतैः सर्वैरभिज्ञानैरभिज्ञाय सुदुःखिता विजगर्हेऽत्र कैकेयीम् क्रोशन्ती कुररी यथा सकामा भव कैकेयी हतोऽयम् कुलनन्दनः कुलमुत्सादितम् सर्वम् त्वया कलहशीलया आर्येण किम् नु कैकेय्याः कृतम् रामेण विप्रियम् यन्मया चीरवसनम् दत्त्वा प्रव्राजितो वनम् एवमुक्त्वा तु वैदेही वेपमाना तपस्विनी जगाम जगतीम् बाला छिन्ना तु कदली यथा सा मुहूर्तात् समाश्वस्य परिलभ्याथ चेतनाम् तच्छिरः समुपास्थाय विललापायते क्षणा हा हतास्मि महाबाहो वीरव्रतमनुव्रता इमान्ते पश्चिमावस्थाम् गतास्मि विधवा कृता प्रथमम् मरणम् नार्या भर्तुर्वैगुण्यमुच्यते सुवृत्तः साधुवृत्तायाः संवृत्तस्त्वम् ममाग्रतः महद्दुःखम् प्रपन्नायामग्नायाः शोकसागरे यो हि मामुद्यतस्त्रातुम् सोऽपि त्वम् विनिपातितः साश्वश्रूर्मम कौसल्या त्वया पुत्रेण राघव वत्सेनेव यथा धेनुर्विवत्सा वत्सला कृता उद्दिष्टम् दीर्घमायुस्ते दैवज्ञैरपि राघव अनृतम् वचनम् तेषामल्पायुरसि राघव अथवा नश्यति प्रज्ञा प्राज्ञस्यापि सतस्तव अचत्येनम् तथा कालो भूतानाम् प्रभवो ह्ययम् अदृष्टम् मृत्युमापन्नः कस्मात् त्वम् नयशास्त्रवित् व्यसनानामुपायज्ञः कुशलो ह्यसि वर्जने तथा त्वम् सम्परिष्वज्य रौद्रयाति नृशंसया कालरात्र्या ममाच्छिद्य हृतः कमललोचना इह शेषे महाबाहो माम् विहाय तपस्विनीम् प्रियामिव यथा नारीम् पृथिवीम् पुरुषर्षभा अर्चितम् सततम् यत्नात् गन्धमाल्यैर्मया तव इदम् ते मत्प्रियम् वीरधनुः काञ्चनभूषितम् पित्रा दशरथेन त्वम् श्वशुरेण ममानघा सर्वैश्च पितृभिः सार्धम् नूनम् स्वर्गे समागतः दिवि नक्षत्रभूतम् च महत्कर्म कृतम् तथा पुण्यम् राजर्षिवंशम् त्वमात्मनः समुपेक्षसे किम् मान्न प्रेक्षसे राजन् किम् वा न प्रतिभाषसे बालाम् बालेन सम्प्राप्ताम् भार्याम् माम् सहचारिणीम् संश्रुतम् गृह्णता पाणिम् चरिष्यामीति यत्त्वया स्मरतन्नाम काकुत्स्थनय मामपि दुःखिताम् कस्मान्मामपहाय त्वम् गतो गतिमताम् वरा अस्माल्लोकादमुम् लोकम् त्यक्त्वा मामपि दुःखिताम् कल्याणैरुचिरम् गात्रम् परिष्वक्तम् मयैव तु क्रव्यादैस्तच्छरीरम् ते नूनम् विपरिकृष्यते अग्निष्टोमादिभिर्यज्ञैरिष्टवानाप्तदक्षिणैः अग्निहोत्रेण संस्कारम् केन त्वम् न तु लप्स्यसे प्रव्रज्यामुपपन्नानाम् त्रयाणामेकमागतम् परिप्रेक्ष्यति कौसल्या लक्ष्मणम् शोकलालसा स तस्याः परिपृच्छन्त्या वधम् मित्रबलस्य ते तव चाख्यास्यते नूनम् निशायाम् राक्षसैर्वधम् सा त्वाम् सुप्तम् हतम् ज्ञात्वा माम् च रक्षो गृहम् गताम् हृदयेनावदीर्णेन न भविष्यति राघव मम हेतोरनार्याय अनघः पार्थिवात्मजः रामः सागरमुत्तीर्य वीर्यवान् गोष्पदे हतः अहम् दाशरथेनोढा मोहात् स्वकुलपांसनी आर्यपुत्रस्य रामस्य भार्या मृत्युरजायत
नूनमन्याम् मया जातिम् वारितम् दानमुत्तमम् याहमद्यैव शोचामि भार्या सर्वातिथेरिह साधु घातय माम् क्षिप्रम् रामस्योपरि रावण समानय पतिम् पत्न्या कुरु कल्याणमुत्तमम् शिरसा मे शिरश्चास्य कायम् कायेन योजय रावणानुगमिष्यामि गतिम् भर्तुर्महात्मनः इतीव दुःखसन्तप्ता विललापायते क्षणा भर्तुः शिरोधनुश्चैव ददर्श जनकात्मजा एवम् लालप्यमानायाम् सीतायाम् तत्र राक्षसः अभिचक्राम भर्तारमनीकस्थः कृताञ्जलिः विजयस्वार्यपुत्रेति सोऽभिवाद्य प्रसाद्य च न्यवेदयदनुप्राप्तम् प्रहस्तम् वाहिनीपतिम् अमात्यैः सहितः सर्वैः प्रहस्तस्त्वामुपस्थितः तेन दर्शनकामेन अहम् प्रस्थापितः प्रभो नूनमस्ति महाराज राजभावात् क्षमान्विता किञ्चिदात्ययिकम् कार्यम् तेषाम् त्वम् दर्शनम् कुरु एतच्छ्रुत्वा दशग्रीवो राक्षसप्रतिवेदितम् अशोकवनिकाम् त्यक्त्वा मन्त्रिणाम् दर्शनम् ययौ स तु सर्वम् समर्थ्यैव मन्त्रिभिः कृत्यमात्मनः सभाम् प्रविश्य विदधे विदित्वा रामविक्रमम् अन्तर्धानम् तु तच्छीर्षम् तच्चकार्मुकमुत्तमम् जगाम रावणस्यैव निर्याणसमनन्तरम् राक्षसेन्द्रस्तु तैः सार्धम् मन्त्रिभिर्भीमविक्रमैः समर्थयामास तदा रामकार्यविनिश्चयम् अविदूरस्थितान् सर्वान् बलाध्यक्षान् हितैषिणः अब्रवीत्कालसदृशम् रावणो राक्षसाधिपः शीघ्रम् भेरीनिनादेन स्फुटम् कोणाहतेन मे समानयध्वम् सैन्यानि वक्तव्यम् च न कारणम् ततस्तथेति प्रतिगृह्य तद्वचस्तदैव दूताः सहसा महद्बलम् समानयंश्चैव समागतम् च न्यवेदयन् भर्तरि युद्धकाङ्क्षिणी इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 32 सर्गः।